హలో नमः सखीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रथसभान्मे गोपाय ये च सभ्या सभासदः तानिन्द्रियावदः कुरु सर्वमायुरुपासता ओम ममा आग्नेवर्चो विहवेश्वस्तु वयन्तेन्ध सर्वं पुषेम मह्यन्नवन्दां प्रतिशश्चतस्रस्त्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्या होतारावणिषन्तपूर्वेरिष्ट स्यामतनुवासुवीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानिगां
गच्छनाहं विश्वे देवासो अधिवोचता मे देवी षड्वीरुरुणः कृणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजया मातनोभ्य मारधामद्विषदे सोमराजन् अग्निर्मण्यं प्रतिनुदन् पुरस्ताददब्धो गोपाः परिवाहिनस्त्वम् प्रत्यञ्जयन्तु निगुतः पुनस्ते महीषां चित्तं प्रबुधा विनेशते धाता धातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमतिशाहम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् ऋव्यजानो महिषः शर्म यगुं सदस्मिन् हवे पुरुहूतः पुरुक्षु सनः प्रजायै हर्यश्वमृडयेन्द्रमाणो रीरिषो मापरादाः येन सपत्नापते भवन्त्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशम् मोग्रञ्जेत्तारमधिराजमग्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिध्यः इमन्नो यज्ञं विहवे जुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये दीनाङ्गरं पुरोर्वमिन्दिरा गृहमेधिनम् पाञ्चरात्रप्रवर्तारं नन्दे नारायणं प्रभुं विश्वक्सेनं दधातार्क्षं भरद्वाजं कपिञ्जलम् वसिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदें स्मरामि यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवाणीतिर्मतिर्मम स्मृते सकलकल्याण भाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति क्षाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ॐ श्री लक्ष्मीनारायणाभ्यां नमः ॐ श्री सीतारामाभ्यां नमः ॐ श्री भूनीला समेत श्रीनिवास परब्रह्मणे नमः श्री केशवादि चतुर्विंशतिमूर्तिभ्यो नमः श्री पराङ्कुश परकालयामुनयति वरादि पूर्वाचार्येभ्यो
नमः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः ते नमस्कारं कुर्यात् श्वासीनः दर्भान्धारयमाणः पवित्रवाणिः प्राणानायम्या ॐ भूः ब्रह्मभूर्भुवस्तु वरो श्रीगोविन्द गोविन्द गोविन्द श्रीमहाविष्णोराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शखाब्दे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्ण कावेर्योर्मध्यदेशे शुभे शोभनस्थले अस्मिन् वर्तमाने व्यवहारिक चान्द्रमानेन प्रभवाति षष्ठिसंवत्सराणां मध्ये श्रीपराभवनाम संवत्सरे दक्षिणाजने ग्रीष्म ऋतौ आषाढमासे कृष्णपक्षे अध्यनवम्यां शुभतिथौ वासरः वासरस्तु शुभवासरे शुभनक्षत्रे कृत्तिका नक्षत्रे शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीदेवदेवोत्तमस्य देवता सार्वभौमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री श्रीनिवासस्वामिनः श्रीमहालक्ष्म्याः पद्मावती देव्याः प्रीत्यर्थं भृगुवासरसन्दर्भे सायङ्काले कुङ्कुमार्चन पूजां करिष्ये तदङ्गनिर्विघ्नेन परिसमाप्तिसिद्ध्यर्थं विश्वक्सेन आराधनं करिष्ये सकलद्रव्यताशुद्ध्यर्थं पुण्याहवाचनं करिष्ये तदङ्गपात्रासाधनं च करिष्येत् ओम श्रीं श्रियै नमः अर्घ्यरूपिण्ये नमः गंगायै पितृप्रेकरायै वाद्यरूपिण्ये नमः सरस्वत्यै अमृतरूपिण्ये आचमनीयात्मन्ये नमः वरुणाय स्नानीयात्मने नमः शान्त्यै शुद्धोदकरूपिण्ये नमः शुद्धोदकः क्रमेण पूर्या शोषणदाहनप्लावनानि कृत्वा ॐ विरजानत्यै नमः आगच्छागच्छागच्छागच्छेत्यावाह्य आगतां तामभ्यर्च्य प्रार्थयेत् ॐ भोः विश्वक्सेनमावाहयामि ॐ भुवः विश्वक्सेनमावाहयामि ॐ सुवः विश्वक्सेनमावाहयामि ॐ भूर्भुवस्सुवः विश्वक्सेनमावाहयामि सूत्रवतीनाथो गजाश्वमुखसेवितः प्रसन्नवदनः शान्तप्रभाकरसमप्रभा नेत्रपाणिर्वृषिकेशो विश्वरक्षापरायणः भक्तान्तराय विद्वंसि आर्यामात्यः कृपानिधिः विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरम् आसीनं तर्जनीहस्तं विश्वक्सेनं तमाश्रये ॐ शमुची नान्यवेत् परितो वदन्ति स विश्वक्सेनान्नयन्ति योऽस्मान् द्वेष्टि च वयं द्विष्मः स विश्वक्सेनाभिवृषिदाहवे ॐ तत्पुरुषाय विद्महे हस्ताय धीमहि तन्नः शान्तः प्रचोदयात् स
सपरिवाराय श्रीमते विश्वक्सेनाय नमः प्रणामा स्वागत प्रतिमा स्थापना सन्निरोध मुख्यां प्रदर्श्य ओम हृदयाय नमः शिरसे स्वाहा शिखाय वौषड कवचाय हम नेत्राभ्यां वौषड अस्त्राय वड विश्वक्सेन मुद्रां प्रदर्श्य सपरिवाराय श्रीमते विश्वक्सेनाय नमः अर्घ्यं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः पाद्यं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः मुखे आचमनीयं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः स्नानं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रयुग्मं समर्पयामि सुवर्णयज्ञोपवीतं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः कुङ्कुमादिपरिमलद्रव्यं समर्पयामि गन्धां धारयामि गन्धद्वारान्दरादर्शान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीकुं सर्वभूतानां तामिहोपक्वजे श्रियम् पुष्पं समर्पयामि पुष्पैः पूजयामि श्रीमते नमः ॐ सूत्रवन्द्या समेताय नमः ॐ सेनेशाय नमः ॐ सर्वपालकाय नमः ॐ शोभनाङ्गाय नमः ॐ मणिकुण्डलधराय नमः ॐ तप्तकाञ्चनभूषणाय नमः ॐ करिवक्त्राय नमः ॐ हरिप्रियाय नमः ॐ सर्वशास्त्रतत्त्वज्ञानाय नमः ॐ सर्वाभीष्टफलप्रदाय श्रीमते विश्वक्सेनाय नमः धूपमाग्रापयामि वाद्यम् ॐ मूर्धानन्दिवोरतिं पृथिव्यामि द्वारसमजातमग्निं कविगं सम्राजमेधिञ्जनानामासन्नापात्रं जनयन्त देवाः ये विश्वजातवेदो भग्नन्नरतिं मम पशोगतमज्ञमावह जीवनं च दिशो दिशा शोषणदाहन प्लावनाभिर्विशोद्य ॐ हं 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 विदमिदं गृहाण स्वाहा ये मध्ये वाणीं समर्पयामि उत्तराभोजनं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मन्दरनीराजनदीपं सन्दर्शयामि मानोहिकं सेद्यातमेदोदामत्वं वेङ्कटरमण गोविन्द अनया ध्यानवाहनादि षोडशोपचार पूजया विश्वक्सेन सुप्रीतः सुप्रसन्नो वरदो भवतु यथास्थानं प्रतिष्ठापयामि ॐ यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन यथास्थानं प्रतिष्ठापयामि आचार्यः पुनः प्राणानायम्य शुद्धिपुण्याः वाचनं करिष्ये इति संकल्प्य ॐ भूमिर्भोम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थे देदेव्यदिदेऽग्निमन्नादमन्नाध्यायाददे शरणं पवित्रं विदतं पुराणं येन भूतस्तरति तिष्कृतानि तेन पवित्रेण शुद्धेन भूतादिपालमरादिन्दरेम विष्णोरराणस्मिष्णो पृष्ठमधि विष्णोऽष्टत्रे स्थो विष्णोऽस्योरसि ध्रुवमसि वैष्णवमसि विष्णवे युवासुवासः परिवीत आगात्स उश्रेयान् भवति जायमानः
तन्धीराजः कवय उन्नयन्ति स्वाधियो मनसा देवयन्तः ग्रीष्मो हेमन्तवतनो वसन्तः शरद्वर्षा सुविदन्नो अस्तु ऋतूनां शतशारदानां निपाते रामभये स्याम धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्रा समतो जयेम धनशत्रोरपगामं गृणाति धन्वना सर्वा प्रतिशो जयेम ॐ आकलशेषु धावते पवित्रे परिशिक्षते उक्थैर्यज्ञेषु वर्धते षण्णो देवीरभिष्टाय आपो भवन्तु भीतये शय्याभिश्रावन्तु नः ॐ आपो वा इदगुं सर्वं विश्वाभूतान्यावः प्राणावावः पशवः नमापमृतमापः सम्राडापो विराडापः स्वराडापः छन्दागुस्यापो ज्योतिगुस्यापो इजोगुस्यापः सत्यम सर्वा देवता वो भूर्भुवः सुवरापो प्रभो यज्ञेषु देवयन्तो अर्चन्द्या वा नमोभिः पृथिवीषद्यै येषां ब्रह्माण्यसामानि विप्र विश्वग्वियन्त्यवरिणो न शाखाः याः परणीर्या फलापुष्पायास्तपुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्त्वगुंहसः अस्मिन् वां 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 परमधामावस्थित मदनुग्रहकाम्यया उद्यतावतार इहाभिमत मन्त्रसिद्धित मन्त्रशरीरो नमो नमः ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् परिवाराय श्रीमते सुदर्शनाय नमः आगच्छागच्छागच्छेत्यावाह्य प्रणामः स्वागता प्रतिमा स्थापना सन्निरोधमुद्यां प्रदृश्य ॐ हृदयाय नमः ॐ शिरसे स्वाहा ॐ शिखाय वौषडो कवचाय ॐ नेत्राभ्यां वौषडे अस्त्राय फट् किरीटा कुण्डला वनमाला श्रीवत्सा कौस्तुभ शङ्खचक्रगदा वनमालमुद्रां प्रदर्श्य कलशोपरिचक्रमुद्रां प्रदर्शयेत् सपरिवाराय श्रीमते सुदर्शनाय नमः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि उपचारिकेन स्नानं समर्पयामि आपोहिष्ठामयो भवस्तान तान ऊर्जे दधातन महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उषतीरिव वातरः तस्मारङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थोपवीतार्थं च अक्षतान् समर्पयामि दिव्य ऊर्ध्वपुण्ड्रं समर्पयामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कुङ्कुमादिपरिमलद्रव्यं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि गन्धद्वारान्तरादर्शान् नित्यपुष्टाङ्करेषिणी ईश्वरीगुं सर्वभूतानां तामिहोमक्वजे श्रियम् पुष्पं समर्पयामि पुष्पैः पूजयामि ॐ आचक्राय नमः ॐ विचक्राय नमः ॐ सुचक्राय नमः ॐ सूर्यचक्राय नमः ॐ ज्वालाचक्राय नमः ॐ महासुदर्शनचक्राय नमः नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि धूपमाग्रापयामि वाद्य प्रत्यक्षदेवं सन्दर्शयामि उद्दीप्य स्वजातवेदो भग्नं पशुतमयवावह जीवनं जदिशो दिशा परिवाराय श्रीमते सुदर्शनाय नमः धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि फलं निवेदयामि ओक्ष्या परिहित्य शोषणदाहनप्लावनाभिर्विशोद्य ॐ देवस्य प्रातविदप्रसवेष्विनार्बाहुभ्य
ऊष्णहस्ताभ्यामाददे मध्ये मध्ये पानीयं नवर्तयामि उत्तराभोजनं नवर्तयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि दिव्यताम्बूलं समर्पयामि पूगीवलैस्वगर्भूरेण नागवल्ले दलेर्युतं दाचूर्णसमायुक्तं ताम्बूलं प्रतिगुह्यताम् मङ्गलनीराजनदीपं सन्दर्शयामि ॐ नयश्चक्राय विद्महे सहस्राराय धीमहि अन्नश्चक्रः प्रचोदयात् वेङ्कटरमण गोविन्द गोविन्द पुरुषणाय नमः यथास्थानं प्रतिष्ठापयामि आपः शिव आपः सन्तु गन्धाः सुगन्धाः पान्तु अक्षताः स्वस्तक्षताः पान्तु दर्भाः स्वस्ति दर्भाः पान्तु पवित्रमस्तु पुण्याहं वाचयिष्ये वाच्यताम् ॐ भगवतो बलेन भगवतस्तेजसा भगवतः कर्म करिष्यामि भगवानेन स्वनीयाम्यस्वरूपस्थित सुचेषरे करसेनेन आत्मनः स्वार्थस्वकर्तृभावेन स्वकीय कल्याणतमः कुङ्कुमार्चन पूजामखिल परिजन परिच्छदान्वितं स्वात्मानं स्वयमेवं प्रीतं कारयितुम् उपक्रमते भगवान् पवित्रं तत्पादं पवित्रं तत्सत्पुण्याहं भवन्तो ब्रुवन्तु भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ एकपदे द्विपदे त्रिपदे चतुष्पदस्य पदसे तहि पद्यसे नमस्ते तुरीयाय दर्शिताय पदाय परोर्जसे सावधो मा प्रापतु एषत्परं ब्रह्मा चतुर्विधः सर्वज्ञः सर्वेश्वरः सर्वदर्शी समूर्तिरसि स्मात्मा समाराधयन् अन्योनादिरनन्तः निर्दोषः भगवान् दीर्घायुरस्तु अक्षतेरक्षतञ्जास्तु ॐ भगवान् वासुदेवो वर्धताम् ॐ भगवान् प्रद्युम्नो वर्धताम् ॐ भगवान् पुरुषो वर्धताम् ॐ भगवान् अच्युतो वर्धताम् शुद्धयेस्तु परो देवो वासुदेवोऽस्तु शुद्धये प्रद्युम्नश्चास्ति शुद्धये अनिरुद्धः केशवश्च श्रीमन्नारायणस्तथा माधवः शुद्धये चास्तु गोविन्दः शुद्धये तथा इत्थमेकायनं प्रोक्तं पुण्याहं दीक्षितोत्तमैः वाचयित्वा तद्भिः समात्मानं प्रोक्षयेत्परा दिवाचयित्वा ॐ यत्पुण्यं नक्षत्रं तद्भद्गुरुवेदो भव्यशं यदा वै सूर्य उदेति धनक्षत्रन्नेति यावदि तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावदि कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते स्वस्ति न इन्द्रो वृद्धश्रवाः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः रथ्यास्म हव्येन नमसोपसज्य मित्रं देवं मित्रधेजन्नोऽस्तु अनुराधान हविषा वर्धयन्तः शतञ्जीवेम शरदः सवीराः ॐ भोः ॐ भुवः ॐ सुवः पवमानः सुवर्जनः पवित्रेण विदर्शनिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आजवः नतवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीध्यते अग्ने कृत्वा क्रतुर्गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवा वीतपृष्ठाः तया वदन्तः सधमाद्येषु
वयज्ञस्यामपतयोरजीनाम् वैश्वानरो रश्मिभिर्मा पुनातु वादः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरीर्यज्ञिये मा पुनीताम् बृहद्भिः सविदस्त्रिभिः वरिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषिभिः संभृतगं रसम् सरस्वगं सपूतमश्नाति स्वदितं मातरिष्वणा पावमानीर्यो अध्येते ऋषिभिः संभृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पैर्मधोदकम् पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवी देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतगं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समीत्या यमो राजा प्रमृणाभिः पुनातु माम् जातवेदमोर्जयन्त्या पुनातु भूर्भुवः सुवः ॐ दक्षय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः साधकहस्तान् दर्भान् गृहीत्वा तान् करकोपरि विन्यस्य साक्षरमर्घ्यपात्रं करक मम पार्श्वे विन्यस्य करकजलं मर्घ्यजलेन सिञ्चन् ॐ अधशान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यसमृद्धिरस्तु ऐशान्यां बहिर्देशे अरिष्टनिरसनमस्तु आग्नेयां यत्पापं तत्परिहतमस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु स्थानानि देशानि सहस्रबाहुः वरेण्यनामा विरजांसि नामा तेभ्यो नमस्ते मयसूयनाय तत्राभिमानं परिरक्षयन्तम् प्राच्यान् दिशि देवो वासुदेवो मार्जयतात्
दक्षिणायां सङ्कर्षणो मार्जयतात् प्रतीच्यां प्रद्युम्नो मार्जयतात् उदीच्या मणिरुद्धो ऊर्ध्वायां यज्ञः संवत्सरो गदाधरो महापुरुषो मार्जयतात् ॐ ब्रह्मसहस्रारहुं प्रतिमन्त्रेण सर्वसंहारादने सम्प्रोक्षयेत् वाद्यम्
ಮಂತ್ರ ಮಂತ್ರಾರ್ಥ ಮಂತ್ರಾರ್ಥ ಮಂತ್ರಾಂಗ ಮಂತ್ರಾಗ್ರ ಮಂತ್ರವೇದ ಮಂತ್ರವೇದ ಸ್ವರೂಪಿಣಿ ಶ್ರೀವೆಂಕಟ ನಾಥ ಮಹಿಷಿ ನಾಮ ಮಹಿಷಿ ಶ್ರಿಯೈ ಕಮಲವಲ್ಲಿಕಾ ಪೂರ್ವ ಉಚ್ಚರಿತ ಏವಂ ಗುಣ ಸಕಲ ವಿಶೇಷಣ ವಿಶಿಷ್ಟಾಯ ಭಕ್ತಸ್ಯ கோத்ரோத்பவஸ்ய பேரு நட்சத்திரம் வீட்டில் இருக்கிறவாறு எல்லா பேரும் ஸ்மரண பண்ணிக்கோங்க. మమ సహకుటుంబానాం క్షేమ స్థైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణాం అభివృద్ధి సిద్ధ్యర్థం సర్వ అర్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం పద్మావతి సమేత శ్రీనివాస స్వామి పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం భృగువాసర సందర్భే మహాలక్ష్మ్యాః ప్రీత్యర్థం కుంకుమార్చన పూజా ఆచార్య శ్రీహస్తేన అధ్యకరిష్యే. ఓం శ్రీమతే కేశవాయ నమః. ఓం నారాయణాయ నమః. ఓం మాధవాయ నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. ఓం మధుసూదనాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం వామనాయ నమః. ఓం శ్రీధరాయ నమః. ఓం హృషికేశాయ నమః. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం వాసుదేవాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం అనిరుద్ధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం అధోక్షజాయ నమః. ఓం నారసింహాయ నమః. ఓం అచ్యుతాయ నమః. ఓం జనార్దనాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం హరయే నమః. ఓం శ్రీకృష్ణాయ నమః. ఓం ప్రకృత్యై నమః. ఓం వికృత్యై నమః. ఓం విద్యాయై నమః. ఓం సర్వభూతహితప్రదాయై నమః. ఓం శ్రద్ధాయై నమః. ఓం విభూత్యై నమః. ఓం సురభ్యై నమః. ఓం పరమాత్మికాయై నమః. ఓం వాచే నమః.
ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मये नमः ॐ लक्ष्म्यै नमः ॐ लक्ष्मी नमः ॐ नित्यपुष्टायै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ आदित्यै नमः ॐ दित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः कमलायै नमः ॐ कान्तायै नमः ॐ कान्तायै नमः ॐ क्षमायै नमः ॐ क्षमायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहपरायै नमः ॐ अनुग्रहपरायै नमः ॐ वृद्धये नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्षै नमः ॐ पद्माक्षी नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ पद्ममालप्रियायै नमः ॐ रमायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दिरायै नमः ॐ
इंदुशीतलायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ आह्लादधनन्यै नमः ॐ पुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवायै नमः ॐ शिवकर्यै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ विश्वधरण्यै नमः ॐ तुष्टये नमः ॐ दुष्टये नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्तायै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्भरायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्यै नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्यै नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ सिद्धये नमः ॐ स्त्रैणसौम्यायै नमः ॐ स्त्रैणसौम्यायै नमः ॐ शुभप्रदायै नमः ॐ शुभप्रदायै नमः ॐ नृपवेश्मगदानन्दायै नमः ॐ नृपवेश्मगदानन्दायै नमः ॐ वरलक्ष्म्यै नमः ॐ वरलक्ष्मी नमः ॐ वसुप्रदायै नमः ॐ वसुप्रदायै ॐ शुभायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ समुद्रधनयायै नमः ॐ जयायै नमः ॐ जयायै नमः ॐ मङ्गलदेव्यै नमः ॐ मङ्गलदेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्षी नमः ॐ प्रसन्नायै नमः ॐ नारायणसमाश्रितायै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः ॐ भुवनेश्वर्यै नमः ॐ महालक्ष्म्यै नमः ॐ महालक्ष्मी ॐ पद्मावती देव्यै नमः ॐ पद्मावती देव्यै नमः नानाविधपरि
हेममालिनीं पद्माक्षीं सर्वभूतेश्वरिन्दिरे अन्तस्ते सर्वभूतानाम् ईश्वरे सर्वसाक्षिणी अशेष जगदीशाने विष्णुवक्षस्थलस्थिते वेंकटरमण गोविंद गोविंद वेंकटरमण गोविंद विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ